साथियों नमस्कार। मैं हूं चंदन और आज मेरे यूट्यूब चैनल पे आप लोग देख रहे हैं यूजीसी नेट JRF 25 कोड के जो नेट एग्ज़ाम होता उसी का प्रश्न पत्र मैं हल कर रहा हूं, तो ध्यानपूर्वक सुनिए और देखिए। तो पहला प्रश्न है कि सूचीद्वयम् आश्रित्य समुचितं मेलयत। तो इसका जो सूची दिया है उस सूची के अनुसार आप लोगों को मेलन करना होगा। तो प्रथम दिया है सति हेतु फलाभावः। तो ये विशेषोक्ति अलंकार का उदाहरण है, सति हेतु फलाभावः। तो ए हो गया 2। और सधर्म वस्तु प्रतिबिंबनम, सधर्म वस्तु प्रतिबिंबनम ये दृष्टांत का है। हेतु विनाम कार्योत्पत्ति ही ये विभावना का है। और डिम्बादेह स्वक्रिया रूप वर्णनम ये स्वभावोक्ति की है। तो 51 का हो गया ए। और सेकंड क्वेश्चन है निर्वचन सिद्धांतानुसारम पंचविध निरुक्तानम क्रमचिनुता। निर्वचन के अनुसार पंचविध जो निरुक्त है उसका क्रम रूप से बताना है। तो सर्वप्रथम आएगा वर्णागम, उसके बाद आएगा वर्ण विपर्जय, उसके बाद आएगा आपका वर्ण विकार, फिर आएगा वर्णनाश, फिर आएगा धात्वार्थ अतिशयः। उसके बाद है सूचीद्वयम् आश्रित्य समुचितं मेलयत। ये अर्थशास्त्र की क्वेश्चन है जो कौटिल्य ने रचा है और इसका जो सही आंसर है मंत्री परिषदि 12 अमात्याः। तो मंत्री परिषद में 12 अमात्य ये मनु स्वीकार करते हैं और मंत्री परिषदि 16 अमात्याः ये बार्हस्पत्यः एवं च मंत्री परिषदि 20 अमात्याः ये औशनशाः मंत्री परिषदि यथा सामर्थ्यम ये कौटिल्य ने ग्रहण किया है। फिर दूसरे नंबर पे आता है उसी प्रकार क्वेश्चन है कि सूचीद्वयम् आश्रित्य परस्परम समुचितं मेलयत। सूची के अनुसार आपको मेलन करना है। तो इसका जो सही आंसर होगा 3 नंबर का होगा, क्योंकि विशिष्ट पदरचना रीति ही ये वामन का है। नकांतमपि निर्भूषम विभाति वनिताननम ये भाम का है। भामः काव्यस्य आत्मा स एवार्थः ये आनंदवर्धनाचार्य का है। और जो विभावानुभाव व्यभिचारिणी संयोगात रसनिष्पत्ति ही ये भरत के अनुसार है। तो इसका सही आंसर 3 हो जाएगा। शिशुपाल वधे प्रयुक्तेन अनूरुसारथिः इति पदेन को ज्ञेयः। यानी शिशुपाल वध में जो प्रयुक्त अनुरूसारथी है उसका पद का ज्ञेय यानी अर्थ क्या है, तो यहाँ सूर्य होगा। न्यायाभिमतम प्रमेयाणम क्रम चिनुता। न्याय दर्शन के अनुसार जब प्रमेय है उनका क्रम आपको चुनना है। तो इसका क्रम ऐसा है, 1 नंबर आंसर हो जाएगा। इसका आंसर है कि ए बुद्धि होगा आगे, बुद्धि के बाद आपका मन आएगा, मन के बाद आपका जो प्रवृत्ति है वो आएगा, फिर दोष आएगा, फिर प्रेत्य भाव आएगा। क्वेश्चन फिर है कि शक्तेः पदार्थांतरत्वं कः स्वीकरोति। तो प्रभाकर मिश्रः शक्तेः पदार्थांतरत्वं स्वीकरोति। का नाम वार्ता। तो कृषि पशुपाल्य वाणिज्या च वार्ता। नागेश भट्टस्य इमे ग्रंथाः। नागेश भट्ट ने कौन कौन सी ग्रंथ लिखे हैं। तो आएगा आपका जो उद्योत है, फिर परिभाषेंदु शेखर है, फिर आपका सिद्धांत मंजूषा है। तो इसका सही आंसर होगा 3।
महाकवीनां पूर्वपरकालक्रमं निरूपयति, यानी कवियों का जो कालक्रम है उनको आपको चुनना है। तो आगे आएंगे भाषः, भाषा हासः कविकुलगुरु, ऐसे कहा है तो भाषा आगे आगे आएंगे, फिर कालिदास आएंगे, फिर भारवी आएंगे, फिर आपका जो माघ है आएंगे, फिर श्रीहर्ष आएंगे, फिर आएगा आपका श्री अश्वघोष प्रणीतः कथा संग्रह ग्रंथः कः। तो अश्वघोष ने कथा संग्रह के आधार पर वो कल्पना मंडितिका एक ग्रंथ लिखा है। सिद्धे शब्दार्थ संबंधे इति कस्य वचनम, ये भाष्यकार का महाकवि पतंजलि का सिद्धे शब्दार्थ संबंधे ऐसे करके उन्होंने भाष्यकार ने लिखा है। फिर आता है सामवेदीय ब्राह्मणेषु परिगण्यन्ते, सामवेदीय ब्राह्मण में उनमें से जो ऑप्शन दिया है इनमें से कौन कौन गना जाता है, माने यानी इनके अंदर आते हैं। तो सामवेदीय ब्राह्मण में आर्षेय ब्राह्मण, फिर छांदोग्य ब्राह्मण, फिर वंश ब्राह्मण आते हैं। मंत्रस्य पंचांगानि यथाक्रमं व्यवस्थापनीयानि, मंत्रस्य पंचांगानि आदौ कर्मणामारम्भोपायः, अनन्तरं पुरुषद्रव्यसम्पद्, तदनन्तरं देशकालविभागः, तदनन्तरं विनिपातप्रतिकारः, अनन्तरं कार्यसिद्धिः। एवं क्रमेण मंत्रस्य पंचांगानि व्यवस्थापनीयानि। तदनन्तरं शाङ्खायन आरण्यकं केन वेदेन सम्बद्धम् अस्ति। तर्हि शाङ्खायन आरण्यकं ऋग्वेदेन सह सम्बद्धम् अस्ति। बहु सरलः प्रश्नः आयाति। भर्तृहरेः गुरोः नाम किम्? भर्तृहरेः गुरोः नाम वशुरातः। वशुरातः भर्तृहरेः गुरोः अस्ति। पञ्चमहायज्ञानां क्रमं चिनुतः, मन्ये सर्वे जानन्ति, सर्वे विदन्ति एव। तर्हि पञ्चमहायज्ञानां क्रमम् आदौ आयाति ब्रह्मयज्ञः, तदनन्तरं देवयज्ञः, तदनन्तरं पितृयज्ञः, एवं च वैश्वदेवयज्ञः, अतिथियज्ञः, एवं क्रमेण पञ्चमहायज्ञानां क्रमम् आयाति। अहं राष्ट्री संगमनी वशूनां चिकितुषी प्रथमा यज्ञियानां तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्यां वेशयन्तीम् इति अयं कस्य सूक्तस्य मन्त्रः? भवन्तः सर्वे जानन्ति एव, अस्य वाक्शुद्धस्य मन्त्र एव। आदौ अहं राष्ट्री संगमनि वशूनां चिकितुषी एवं रूपेण आयाति। तर्हि सूक्तस्य कण्ठस्थीकरणम् अत्यावश्यकं भवति। भाषायाः आकृतिमूलकवर्गीकरणे एतान् यथाक्रमं व्यवस्थापयतः। यत् भाषायाः आकृतिमूलकवर्गीकरणम् अस्ति, तर्हि आकृतिमूलकवर्गीकरणे क्रमेण यथाक्रमं स्थापयतः। आदौ पूर्वयोगात्मकः, तदनन्तरं मध्ययोगात्मकः, तदनन्तरम् अन्त्ययोगात्मकः, अन्ते च पूर्वान्तयोगात्मकः, एवं रूपेण क्रमेण आकृतिमूलकवर्गीकरणे आयाति। मनुस्मृत्यानुसारेण धर्मलक्षणानि यथाक्रमं व्यवस्थापनीयानि। यदि भवन्तः मनुस्मृतेः द्वितीयाध्यायः पठितमस्ति, तर्हि आदौ तत्र एवं श्लोकः आयाति। श्रुतिः स्मृतिसदाचार स्वस्य च प्रियमात्मनः एतं चतुर्विधं प्राहुः साक्षाद्धर्मस्य लक्षणं। तर्हि आदौ वेदः नाम श्रुतिः, स्मृतिः, तदनन्तरं सदाचारः, तदनन्तरम् आत्मनः प्रिय वा स्वस्य च आत्मनः प्रिय, एवं रूपेण पुरुषसिद्धौ हेतुर्भवति सांख्यकारिकायाम्। एवमस्ति। संघातपरार्थत्वात् त्रिगुणादिविपर्जयात्, अत्र संघातपरार्थत्वम् अस्ति, तर्हि अनायासेन एव
तृतीयविकल्पः समीचीनः। वैशेषिक अभिमतसंस्कारभेदेषु परिगण्यन्ते। वैशेषिकाभिमतसंस्काराभेदेषु परिगण्यन्ते। तर्हि अत्र क्रम एवमस्ति, वेगः, भावना एवं च स्थितिस्थापकः। तर्हि चतुर्थविकल्पः समीचीनः। भारवीप्रणीतं किरातार्जुनीयमहाकाव्यं कति सर्गात्मकं? सर्वे एव विदन्ति एव, 18 सर्गात्मकं किरातार्जुनीयमहाकाव्यं। तदनन्तरं क्षमा, मध्ये मध्ये काचित् समस्या आयाति। तर्हि पश्यामः, सूचिद्वयमाश्रित्य समुचितं मेलयत। तर्हि ब्राह्मणं क्षत्रियवैश्यशूद्रं। तर्हि ब्राह्मणं कुशलं पृच्छेत्, क्षत्रियम् अनामयं पृच्छेत्, तदनन्तरं वैश्यं क्षेमं पृच्छेत्, अनन्तरं शूद्रम् आरोग्यं पृच्छेत्। सत्यमेव मर्त्यः पच्यते शस्यमिवाजायते पुनः इति वाक्यं कस्याम् उपनिषदि प्राप्यते? भवन्तः ध्यानेन द्रष्टुं शक्नुवन्ति यत् अस्य वाक्यस्य कठोपनिषदि एव वर्तते इदं वाक्यं। तर्हि परीक्षायां यत् उपनिषदि वाक्यमस्ति तत् कण्ठस्थीकरणम् अत्यावश्यकं भवति। कारणं मध्ये मध्ये वाक्यं पृच्छेत्, एवं कस्याम् उपनिषदि, एवं कस्य सूक्तस्य, एवमेवम् आयाति। तर्हि आदौ अवधारणीयः विषयः अस्ति सूक्तस्य कण्ठस्थीकरणम्, एवं च उपनिषदि यद् वाक्यमस्ति, शान्तिमन्त्रमस्ति, तदेव स्मरणं कर्तव्यं। तदनन्तरम् अर्थविस्तारस्य उदाहरणम् एतत्। प्रवीणः अर्थविस्तारस्य उदाहरणं। सूचिद्वयमाश्रित्य परस्परं समुचितं मेलयत। तर्हि अनार्कली यत् वी राघवन् कवि अस्ति, आधुनिककवि, स एव रचितं। तदनन्तरं सत्याग्रहगीता, पण्डिताक्षमराव, मालविकाग्निमित्रं, भवन्तः सर्वे जानन्ति एव, कालिदासः मालविकाग्निमित्रं रचितं। दशकुमारचरितं तु प्रसिद्धमस्ति, दण्डीनारचितं। प्रतीत्यसमुत्पादस्य हेतूपनिबन्धनक्रमो भवति। तर्हि अत्र आदौ आयाति अङ्कुरात् काण्डम्, एवं च काण्डानालः, अनन्तरं नालाद् गर्भः, अनन्तरं ततः शूकम्, अनन्तरं ततः पुष्पम्। तर्हि तदनन्तरं विनियोगविधेः सहकारिभूतानां षट्प्रमाणानां क्रमं चिनुत। तत्र बहु समयः गच्छति एव, तर्हि अहं केवलम् उत्तरं कारयामि। भवन्तः द्रष्टुं शक्नुवन्ति यत् पायिण्ट् औट् कृतं मया, तदेव उत्तरमस्ति। तर्हि विनियोगविधेः सहकारिभूतानां षट्प्रमाणानां क्रमं भवति चतुर्थविकल्पः समीचीनः। लोकमान्यतिलकं यत् अभिमतमस्ति कृतिकाकालस्य, तत् कालः भवति तृतीयविकल्पः समीचीनं। तत्त्वमसीति वाक्यं सम्बन्धत्रयेण अखण्डार्थबोधकं भवति। तत्र सम्बन्धत्रये परिगण्यते। चतुर्थः विकल्पः समीचीनः। शौशिरीशाखा केन वेदेन सम्बद्धः? ऋग्वेदेन सह शौशिरीशाखा सम्बन्धः। नियमसारग्रन्थस्य कर्ता कः? नियमसारग्रन्थस्य कर्ता कुन्दकुन्दः।
महाभाष्यस्य इमाः टीकाः यथाकालं व्यवस्थापित, यानी महाभाष्य की जो टीका हैं यथाकाल क्रम के अनुसार आपको चुनना है। तो यहाँ प्रथम विकल्पः समीचीनः हो जाएगा। ब्रह्म वै मंत्रः इति वाक्यं कस्य ब्राह्मणस्य अस्ति, तर्हि ब्रह्म वै मंत्रः शतपथब्राह्मणस्य एव वाक्यमस्ति। जैनमते त्रषः कतिविधः, त्रषः जैनमते चतुर्विधः त्रषः अस्ति। प्रत्यभियोगं कुत्र कुर्यात् नाम कलहे प्रत्यभियोगं कुर्यात्। कंटकादिजन्यं दुःखमेव नरको भवति इति कस्य मतम् इति चार्वाकस्य मतम्। प्रकरणे यथाक्रम प्रत्ययाः व्यवस्थापनीयाः। भवन्तः जानन्ति एव, सामान्यः प्रश्नः अस्ति व्याकरण सम्बद्धः। ये व्याकरणमूलग्रन्थः पठितः चेत् तस्य कृते बहु सहजः बहु सुकर एव भवति। तर्हि आदौ अत्र प्रथमः विकल्पः समीचीनः। विषयानुसारेण अभिलेखाः कति प्रकारकाः। विषयानुसारेण अभिलेखाः चतुर्थः विकल्पः समीचीनः। संगीरन्ते इत्यत्र केन सूत्रेण आत्मनेपदं, तत्र यत्र समः प्रतिज्ञाने इति सूत्रेण संगीरन्ते इति आत्मनेपदं भवति। शुचिद्वयमाश्रित्य समुचितं मेलयत। अत्र भवन्तः सर्वे जानन्ति एव, वैदिकविषयप्रश्नाः। तर्हि द्वितीयः विकल्पः समीचीनः अस्ति। शब्दमात्रलङ्काराः के, तर्हि अत्र चतुर्थः विकल्पः समीचीनः। वक्रोक्तिः अनुप्रासः यमकम्। सर्वनामस्थानसंज्ञाविधायकसूत्रं किं, तर्हि षुडनपुंसकस्य एव षुडनपुंसकम् इति सूत्रमस्ति। तस्य सूत्रस्य एव सर्वनामस्थानसंज्ञाविधानं भवति। लक्षणाया उपपत्तये प्रथमो हेतु कः। लक्षणाया उपपत्तये प्रथमहेतु मुख्यार्थवादः। तीर्थोदकं स वह्निश्च नान्यतः शुद्धिमर्हत। उत्तररामचरिते अस्ति, यत् रामः एव वदति सीतायाः यत् शुद्धतार्थमेव तीर्थोदकं स वह्निश्च नान्यतः शुद्धिमर्हत। प्रगृह्यसंज्ञाविधायकानि सूत्राणि सन्ति। तर्हि आदौ इदुदे द्विवचनं प्रगृह्यम्, एवं च अदोषो मात्, एवं च प्लुतो प्रगृह्य अचिनित्यम्। तत्र द्वितीयः विकल्पः समीचीनमस्ति। आदौ नाम इदुदे द्विवचनं प्रगृह्यं, तदनन्तरम् अदोषो मात्, एवं च निपात एकजना। निर्विकल्पसमाधेः विघ्नानां क्रमः चिनुता। निर्विकल्पसमाधेः विघ्नानां क्रमः, अत्र द्वितीयः विकल्पः समीचीनः अस्ति। मनुस्मृत्यानुसारेण द्युतस्य इमानि लक्षणानि, तर्हि मनुस्मृत्यानुसारेण द्युतस्य इमानि लक्षणानि भवति। अत्र तृतीयः विकल्पः समीचीनं। सूचिद्वयमाश्रित्य समुचितं मेलयत। अत्र द्वितीयविकल्पः समीचीनमस्ति। एषु गद्यकाव्यकारान् चिनुत। तर्हि अत्र अस्य प्रश्नस्य समीचीनं यत् उत्तरमस्ति तत् प्रथमः विकल्पः। का अस्ति गणिकानायिका कृतिः, तर्हि मुच्छकटिके यद् गणिकानायिका अस्ति। सूचिद्वयमाश्रित्य समुचितं मेलयत। अत्र प्रथमः विकल्पः समीचीनः। काव्यप्रकाशस्थकाव्यप्रयोजनानां समुचितं क्रमं चिनुत। अत्र तृतीयविकल्पः समीचीनः। अशोकस्य धौलीशिलालेखः कस्मिन् राज्ये वर्तते। ओडिसाराज्ये एव धौलीशिलालेखः वर्तते। शिवसङ्कल्पसूक्तस्य ऋषिः कः। याज्ञवल्क्यऋषिः शिवसङ्कल्पसूक्तस्य ऋषिः वर्तते। सूचिद्वयमाश्रित्य समुचितं मेलयत। अत्र तृतीयः विकल्पः समीचीनमस्ति। महर्षिवाल्मीकिः क्रन्दनरतां क्रौञ्चीं कस्या नद्या तीरे ददर्श। तमसायाः। भवन्तः सर्वे जानन्ति यत् रामायणस्य आदौ यदा मानिषादप्रतिष्ठां तमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधिः काममोहितं। शोकः श्लोकत्वमागतः इति महर्षिवाल्मीकि विषये वर्णितमस्ति। तर्हि तमसाः नद्याः तटे एव एवं विषयं दृष्टवान् अस्ति महर्षिवाल्मीकिः। सूचिद्वयमाश्रित्य परस्परं समुचितं मेलयते। अत्र प्रथमः विकल्पः समीचीनमस्ति।
निरुक्तानुसारं निपातभेदेषु परिगण्यते। अस्य प्रश्नस्य तृतीयः विकल्पः समीचीनः। याज्ञवल्क्यस्मृतौ प्रथमाध्याये कति प्रकरणानि सन्ति? 13 प्रकरणानि सन्ति। उच्चावच्चाः वचाः पदार्थाः भवन्ति इति कस्य मतं? गार्ग्यस्य मतं। गणनानुसारेण यथाक्रमं धातवः सम्पादनीया। अस्य प्रश्नस्य चतुर्थः विकल्पः एव समीचीनः। इदमस्ति भासप्रणीतमहाभारत आश्रितं रूपकं। तर्हि महाभारत आश्रितं यत् रूपकमस्ति तत् मध्यमव्यायोगः। अभिलेखशास्त्रविदां नामानि यथाक्रमं व्यवस्थापयत। अत्र द्वितीयः विकल्पः समीचीनः अस्ति। संस्कृतभाषायां कति ध्वनयः सन्ति? तर्हि अत्र चतुर्थः विकल्पः समीचीनः। पुरुषबहुत्वसिद्धौ हेतवः भवन्ति। अत्र द्वितीयः विकल्पः समीचीनः। सामवेदीयसप्तस्वराणां क्रमं चिनुत। अत्र अस्य श्लोकस्य काचित् विप्रतिपत्तिः अस्ति। तर्हि भवन्तः यदि विदन्ति तर्हि कमेण्ट् बाक्स् मध्ये एव सूचयन्तु। पर्वतः काञ्चनमय बह्निमान् धूमाद् इत्यत्र को हेत्वा भाषा? अत्र स्वरूपासिद्धे हेत्वा भाषा। कौटिल्य अर्थशास्त्रे सप्तमाधिकरणस्य नामम् अस्ति षाड्गुण्याधिकरणम्। बौद्धमते निर्विकल्पकः भवति कल्पनापोढं। कालक्रमेण इमे अभिलेखाः व्यवस्थापनीयाः। अत्र द्वितीयः विकल्पः समीचीनः। महाभाष्यकारानुसारेण कात्यायनः कुत्रत्यः? तर्हि महाभाष्यानुसारेण कात्यायन दाक्षिणात्यः एव भवति। शतं वर्गे एते भाषे स्तः। अत्र प्रथमविकल्पः अवेस्ता एवं च संस्कृतम्। आचार्याणां कालक्रमेण सम्प्रदायानां पूर्वपरक्रमं चिन्ता। अत्र द्वितीयः विकल्पः समीचीनः। इमे शिलालेखाः ब्राह्मीलिप्या वर्तन्ते। तर्हि अत्र प्रथमः विकल्पः समीचीनं। सूचिद्वयमाश्रित्य परस्परं समुचितं मेलयत। अत्र द्वितीयः विकल्पः समीचीनः। काव्ये ध्वनेः स्थितौ एताः विप्रतिपत्तयः सम्भवन्ति। अस्य प्रश्नस्य तृतीयः विकल्पः समीचीनः। काव्यप्रकाशस्थकाव्यलक्षणे अललङ्कृतिः पुनः क्वापि इत्यत्र अललङ्कृति इति पदे किं लिङ्गं किं च वचनं? तर्हि स्त्रीलिङ्गं द्विवचनं। गिरिनारशिलालेखे का लिपिः प्राप्यते? ब्राह्मीलिपिः। सूचिद्वयमाश्रित्य यथा योग्यं मेलयत। अत्र चतुर्थः विकल्पः समीचीनः। सूचिद्वयमाश्रित्य यथा योग्यं मेलयत। अत्र द्वितीयः विकल्पः समीचीनः। रामायणाश्रितौ ग्रन्थौ इमे। तर्हि रामायणाश्रितौ ग्रन्थौ आदौ कुन्दमाला एवं च प्रतिमानाटकम्। ब्रह्मणो जिज्ञासा ब्रह्मजिज्ञासा इत्यत्र षष्ठी भवति कर्मणि। विश्वपा शब्दस्य द्वितीया बहुवचने विश्वपः इति। वर्णा अवरोहक्रमेण छन्दसां क्रमं चिन्ता। अत्र चतुर्थः विकल्पः समीचीनः। सूचिद्वयमाश्रित्य समुचितं मेलयत। अत्र द्वितीयः विकल्पः समीचीनः। अधोलिखितकविकृतीनां क्रमं चिनुत। अत्र प्रथमः विकल्पः समीचीनः। तदनन्तरं सूचिद्वयमाश्रित्य समुचितं मेलयत। अत्र द्वितीयः विकल्पः समीचीनः। पररूपसन्धेः एतत् उदाहरणद्वयम्। अत्र द्वितीयः यत् विकल्पम् अस्ति तदेव समीचीनं। तदनन्तरम् अनुच्छेदम् अस्ति। अनुच्छेदं दृष्ट्वा एव तस्य प्रश्नस्य उत्तरं दास्यामः। आसक्तिर्भवति। अत्र प्रथमविकल्पः बुद्धिविच्छेदः। बह्निना सिञ्चति इति कुतो न वाक्यं? यत् यज्ञता अभावात्। वाक्याच्चैव भवति महावाक्यं। प्रतीतिपर्यवसानाविरह भवति आकाङ्क्षा। वाक्यं कतिविधं? द्विविधं वाक्यं। केषां वस्तु प्राप्य प्रकाशकारित्वम् इन्द्रियाणां। कस्य ज्ञानस्य करणम् इन्द्रियं भवति? तर्हि निर्विकल्पकज्ञानस्य। इन्द्रियजन्यज्ञानं भवति प्रत्यक्षप्रमा। एवं निर्विकल्पकज्ञानस्य किं लक्षणं? नामजात्यादियोजनाहीनं ज्ञानं निर्विकल्पकज्ञानं। निर्विकल्पकप्रत्यक्षे को व्यापारः? इंद्रियार्थसन्निकर्षः। तो मैंने
100 क्वेश्चंस हल करा है। और आप लोगों को यदि अच्छा लगता है तो ज़रूर लाइक, शेयर एवं सब्सक्राइब करिए और मित्र के समीप को आप शेयर कीजिए। धन्यवाद। और